स्वस्तिनं भगस्वस्ति देव्यादिर्वर्णः स्वस्ति पूषासुरो दधातु नः स्वस्ति द्यावा पृथिवी सुचेतनः स्वस्ति वायुं नामहे सोमं स्वस्ति भुवनस्य यस्पतिः बृहस्पति सर्वगं स्वस्ति स्वस्ति आदित्यासो भवन्तु नः विश्वे देवानो अद्यः स्वस्ति वैश्वानरो वसुरग्नि स्वस्ति देवाविन्दभिर्भव स्वस्ति स्वस्ति नो रुद्रपातग्वंहस स्वस्ति मित्रावरुणः स्वस्ति पत्ते रेवतिः स्वस्ति न इन्द्रस्याग्नि स्वस्ति नो अदिते कृते स्वस्ति पन्दामनुचरेम सूर्या चन्द्रमसा मिहो पुनर्दताग्नता जानता संगमे वहि स्वस्त्ययनं ताररिष्टनेमि महद्भुतं वायसं देवतानामसुरग्निमिन्द्रं समस्तु बृहद्यसो नामामि वारोमः अंहोमुचमाङ्गिरसं हयं च स्वस्त्यात्रेयं मनसा च तारक्ष्यं प्रियत्माणिः शरणं प्रपद्ये स्वस्ति संवादे स्वभयन्नो अस्तु शुभं माङ्गल्यं ददातु ओमानो भद्राकृतमो यन्तु विश्वतो दब्धासो अपरीतासि उद्भिदः देवानो